ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणे भवामः। अस्य रक्ताद्यर्थकप्रकरणस्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। तस्मिन् दशमे पाठे वयं तत्र सर्वादौ सूत्रं पठितवन्तः, शुक्राद्घन् इति। ततः तस्य रूपम् अस्माभिः निर्मितं तत्र शुक्रियं, नाम शुक्र इत्यस्मात् शब्दात् सास्य देवता इत्यस्मिन् अर्थे घन् इति प्रत्ययो भवति इति पठितम्। घकारस्य इयादेशः भवति इति वयं जानीमः, अतः शुक्रियम् इति रूपं तत्र साधितं। नाम तद् इदं हविः यस्य देवता शुक्रः। तदनन्तरम् अस्माभिः सूत्रं पठितम् अपोनप्तृभ्यां घः इति। तत्र सूत्रेण अपोनपात् इति तकारान्तस्य शब्दस्य स्थाने अपोनप्तृ इति ऋकारान्तः आदेशः क्रियते। एवमेव अपान्नपात् इत्यस्य तकारान्तस्य शब्दस्य स्थाने अपान्नप्तृ इति ऋकारान्तः आदेशः कृतः। तेन आदेशः भवति, परन्तु प्रत्ययोऽपि विधीयते, नाम घप् प्रत्ययः अपि विधीयते। नाम घप् प्रत्यये सन्नियोगे सत्येव अयम् आदेशः इत्यर्थः। अतः तत्र अपोनप्त्रियम् अपान्नप्त्रियम् इति तत्र रूपं भवति। तत्र च अपोनपात् अपान्नपात् च देवता, नाम एते तत्र द्वे देवते स्तः, तयोः विषये इदमुच्यते। अतः अपोनपात् देवता यस्य तद् अपोनप्त्रियं भवति, अपान्नपात् देवता यस्य तत् अपान्नप्त्रियं हविः भवति इत्यर्थः। अग्रे उच्यते प्रत्ययसन्नियोगेन तूक्तं रूपं निपात्यते इति। नाम प्रत्ययसंयोगेन एव इदं रूपं निपातितं भवति। ततश्च तत्र अपोनपाते अपान्नपाते इत्यादि तत्र प्रैषे मूलशब्दः अपोनपात् अपान्नपात् इति तकारान्तः एव श्रूयते, तस्य चतुर्थीविभक्तेः एकवचनमेव श्रूयते इति अयं विचारः एतत् सूत्रगतः अस्माभिः गतपाठे पठितः। ततः परं सूत्रं पठितं छच इति। तत्र यथासङ्ख्यनियमनिवृत्तिः भवतु उभाभ्यामपि शब्दाभ्यां तत्र छप्रत्ययः भवतु। नाम अपोनप्तृ अपान्नप्तृ इति यौ आदेशौ तत्र अपोनपात् अपानपात् इत्यनयोः स्थाने क्रियेते, ताभ्यां छप्रत्ययः स्यात् इति। अतः उभाभ्यां छप्रत्यये सति अपोनप्त्रियम् अपान्नप्त्रियम् इति तत्र उदाहरणं सिद्ध्यति। घप्रत्ययपक्षे सति तु अपोनप्त्रियम् अपान्नप्त्रियम् इत्यादिषु तत्र ह्रस्वः एव इकारः श्रूयते इत्यर्थः। ततः वार्तिकं पठितम् अस्माभिः छप्रकरणे पैङ्गाक्षीपुत्रादिभ्यो उपसङ्ख्यानम् इति। पैङ्गाक्षीपुत्रीयं तारणबिन्दवीयम् इति उदाहरणद्वयं तत्र पठितं। ततः परं सूत्रं वार्तिकमेव पठितम् इतोपि शतरुद्रात् खच इति। नाम शतरुद्र इत्यस्मात् शब्दात् घप्रत्ययः छप्रत्ययश्च भवति। अतः शतन्रुद्राः देवता अस्य इत्यस्मिन् अर्थे तत्र शतरुद्रीयं शतरुद्रीयम् इति रूपं सिद्धं भवति। सम्यक् तत्र द्विगोर्लुग्नपत्ये इत्यनयोः तु इत्यनेन तु घच्छयोः विधानसामर्थ्यात् लुग्न भवति इति तत्र उच्यते। ततः तत्र सूत्रानन्तरं पठ्यते महेन्द्राद् घाणुं च इति।
नाम महेन्द्र न पठितम् अस्माभिः सूत्रं महेन्द्रशब्दात् सास्यदेवता इत्यस्मिन् अर्थे घ प्रत्ययः अणप्रत्ययश्च भवति चाच्छः चकारो भवति एवञ्च रूपत्रयं भवति महेन्द्रियं हविः माहेन्द्रं हविः महेन्द्रियं हविः एवं त्रीणि रूपाणि तत्र लब्धानि ततः परं सूत्रं पठितम् अस्माभिः सोमाट्यण् सोम इत्यस्मात् सास्यदेवता इत्यस्मिन् अर्थे सौम्यम् इति रूपं भवति पक्षे सौमी ऋक् इत्यपि रूपं भवति इत्यर्थः टित्वात् ङि भवति इत्यर्थः सम्यक् ततः परं सूत्रम् अस्माभिः आरब्धं वायुवृतुविदुषो यत् इति तत्र वायुशब्दात् ऋतुशब्दात् पितृशब्दात् उषस् शब्दाच्च सास्यदेवता इत्यस्मिन् अर्थे यत् प्रत्ययः भवति इत्युच्यते तत्र अस्माभिः वायुः देवता अस्य हविषः इति वायव्यं हविः इति अपि च ऋतुः देवता अस्य हविषः इति ऋतव्यं हविः इति च उदाहरणम् अस्माभिः दृष्टम् सम्यक् ततः पितृशब्दसम्बद्धम् उदाहरणं द्रष्टव्यमस्ति उषस् शब्दसम्बद्धं चापि उदाहरणं द्रष्टव्यमस्ति तत्र पितृशब्दसम्बद्धं यदुदाहरणं तत्र कश्चन विशेषः अस्माभिः रीङ् घृतः इत्यनेन सूत्रेण आरब्धः तत्र पठितम् अकृद्यकारे असार्वधातुके यकारे चौ च परे ऋदन्ताङ्गस्य रीङादेशः स्यात् इति अस्माभिः तत्र सूत्रं पठितं पित्र्यम् इत्यस्य रूपस्य तु निर्माणम् अथवा रूपसिद्धिः तु कर्तव्या अस्ति अधुना अस्माभिः एतावान् विषयः तत्र गतपाठे पठितः गतपाठस्य अन्ते च व्याख्यायाः पङ्क्तिः इत्थमासीत् अकृत्सार्वधातुकयोः इत्यतः अकृत्सार्वधातुकयोः इति चौच इति सूत्रञ्च नाम अनुवर्तते तदाह अकृदित्यादिना नाम तदेव सूत्रार्थः एव अस्माभिः दृष्टः कस्य रीङ् घृतः इत्यस्य इति एतावान् विषयः गतपाठे पठितः अभूत् अधुना तावत् एकादशस्य पाठस्य भवति तत्र आरम्भः एकादशे पाठे अस्मिन् अधुना अस्माभिः तत्र अग्रे पितृम् इत्यस्य रूपस्य सिद्धिः कर्तव्या वर्तते सम्यक् तर्हि तत्रोच्यते पितृशब्दात् यत् प्रत्ययः सास्य देवता इत्यस्मिन् अर्थे पितृशब्दः वेदे अर्थान्तरेषु अपि प्रयुक्तः वर्तते अतः निघण्टौ निरुक्ते वा तस्य अर्थान्तराणि अपि सकृत् द्रष्टव्यानि सम्यक् अस्तु एवं तर्हि पितरः देवता अस्य इति इत्यस्मिन् विग्रहे इति विग्रहः क्रियते कथयति व्याख्याता यति पितृशब्दस्य री आदौ यत् प्रत्ययः भवति केन भवति वायुवृतुविदुरसो यत् इत्यनेन भवति का स्थितिः पितृ या इत्यवस्थायां तत्र रीङ् घृतः इति खलु सूत्रं पठितं पश्यन्तु अकृद्यकारे सार्वधातुके किमुच्यते अकृद्यकारे असार्वधातुके यकारे चौ च परतः तर्हि अत्र यः यत् इति प्रत्ययः वर्तते एवं खलु तस्य यत् इति प्रत्ययस्य अकृत्वं वर्तते नाम कृत्संज्ञकः सः नास्ति एवं किल पुनश्च तत्र
असार्वधातुकसंज्ञकः यकारः अपि एषः वर्तते। एवं मानव तत्र यद्यपि तत्र वयं सार्वधातुकसंज्ञाविधायकं यदि सूत्रं पश्यामः, किं तिंशित् सार्वधातुकं तेन किमुच्यते? धातोः विहिताः तिङः शितश्च प्रत्ययाः सार्वधातुकसंज्ञकाः सन्ति भवन्ति इति तेन उच्यते, एवं खलु? तत्रैव आर्धधातुकं शेषः इति यदि कथयामः तर्हि तन्नाम तत्र तिङ्भिन्नाः शिद्भिन्नाः च भवन्ति ये, एवं किल? तेषाम् आर्धधातुकसंज्ञा इत्युच्यते। तेऽपि यदि धातोः एव विहिताः भवेयुः तर्हि, एवं खलु? ये तु धातोः प्रत्ययाः न विहिताः सन्ति तेषां तु सार्वधातुकत्व अथवा आर्धधातुकसम्बन्धः न भवति, एवं किल? पश्यन्तु, तत्र अयं विषयः अत्रैव स्पष्टीकर्तव्यः, अन्यथा तत्र प्रकृते यः यत् इति प्रत्ययः विहितः सः यत् इति प्रत्ययः तिङ् न दृश्यते, न च षित् दृश्यते, अतः तस्य आर्धधातुकसंज्ञा स्यात् खलु वा न वा? तादृशजिज्ञासायां जातायां तत्र उच्यते आर्धधातुकं शेषः, नाम तिङ्भिन्नाः शिद्भिन्नाः यदि केचन सन्ति तेऽपि धातोः विहिताः एव स्युः, धातोः विहिताः शेषाः तिङ्भिन्नाः शिद्भिन्नाश्च आर्धधातुकसंज्ञाः भवन्ति इति। सम्यक्। अयञ्च अस्माकं यः यत् प्रत्ययः वर्तते, वायुर्दृशो यत्, सः तु धातोः न विहितः वा न वा? सः यत् धातोस्तु न विहितः, सः यत् धातोः न विहितः इति कृत्वा तस्य सार्वधातुकत्वम् अपि नास्ति, आर्धधातुकत्वम् अपि नास्ति। सार्वधातुकत्वं यदि धातोः अपि विहितः अभविष्यत् तर्हि अपि सः तिङ् नास्ति षिद् नास्ति इति कृत्वा तस्य आर्धधातुकत्वं वक्तुं शक्नुमः स्म, परन्तु प्रकृते अयं यत् अस्माभिः धातोः न विहितः वर्तते, अयं तु अस्माभिः प्रातिपदिकात् विहितः वर्तते, तच्च प्रातिपदिकं पितृ इति। अतः यदुक्तं, किमुक्तम्? अकृतयकारे असार्वधातुके यकारे अयञ्च असार्वधातुकः एव वर्तते। सम्यक्। च्वौ च परे, नाम च्विप्रत्ययः च यदा परतः भवति तदा ऋदन्तस्य अङ्गस्य रीङादेशः स्यात् इति। तर्हि अस्माकं सविधे पितृ य इत्यवस्थायां ऋदन्तम् अङ्गं किं वर्तते इति चेत् पितृ इति वर्तते। कुतः तद् ऋदन्तम् इति चेत् ऋ इति तस्य अन्ते वर्तते, अतः तद् ऋदन्तम्, एवं किल? अतः तस्य स्थाने रीङ् इति आदेशो भवति। तर्हि का स्थितिः जायते? पित् री य इति स्थितिः जायते। तद् व्याख्याता कथयति, ङिच्च इत्यन्तादेशः, नाम अयं रीङ् ङित् वर्तते, अतः अन्तादेशः नाम अन्तः अन्त्यः यः वर्तते पितृशब्दे ऋवर्णः तस्य स्थाने अयमादेशः। अतः तत्र पित् पित् रि पितरि पित्री इति जायते वस्तुतः। पित्री या अग्रे उच्यते यस्येति च इति ईकारलोपः, मूले उक्तं खलु यस्येति च। रि इति यः आदेशः विहितः तस्मिन् यः ईकारः तस्य लोपो भवति, अतः पितृ य पित्र्य मेलनेन पित्र्य इति लभ्यते। ततः पित्र्य इत्यस्मात् सुप्रत्ययः अम्, पूर्वरूपं पित्र्यं हविः, नाम पितरः देवताः अस्य इति पित्र्यं हविः
इति एवं रीत्या तत्र अस्माभिः तत्र उच्यते, रूपसिद्धिः क्रियते। अग्रे कथयति व्याख्याता एतत् सम्बद्धं विशिष्टं कञ्चन विचारं कथयति किं क्यचि पित्रीयति इत्यादौ अङ्गकार्ये कृते पुनर्नाङ्गकार्यम् इति वचनात् अकृत्सार्वधातुकयोः इति दीर्घे अप्राप्ते इकारोच्चारणम् इति। क्व पित्रीयति इति। तर्हि अत्रापि पश्यन्तु, अत्र नाम पितरम् आत्मनः इच्छति इत्यादि इति अर्थे सुपात्मनः क्यच इत्यनेन सूत्रेण क्यच् प्रत्ययः भवति। कस्मात् शब्दात्? पितृशब्दात्। तत्रापि पितृ अम् इति द्वितीयान्तात् भवति। पितृ अम् क्यच्, अमः लुक् भवति पितृ य। सम्यक्। तर्हि प्रकृते अपि पितृ य इत्यवस्थायां रीङ् ऋतः अकृत् यकारः असार्वधातुकसंज्ञकः यकारश्च परतः भवति, सः सर्वोऽपि अत्र वर्तते, अतः रीङ् आदेशः भवति। तर्हि पित्रीय इति तत्र नामधातुः सम्पद्यते। पित्रीय इति नामधातोः तद् लटितपिशपि पित्रीयति इति रूपं लट्लकारे सिद्धं भवति। सम्यक्। तत्र उच्यते अङ्गकार्ये पित्रीयति इत्यादौ अङ्गकार्ये कृते पुनर्नाङ्गकार्यम्। एवं खलु, नाम पितृशब्दात् क्यच् खलु विहितः, अतः पितृशब्दः अत्र अङ्गरूपः। यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम्, तस्य अङ्गसम्बन्धी कार्यम् एकं जातं। किं? रीङ्आदेशः कृतः खलु। एवं किल? अङ्गकार्ये कृते पुनर्नाङ्गकार्यं, नाम पुनः अङ्गकार्यं न भवति। तर्हि किम् इति वचनात् अकृत्सार्वधातुकयोः इति दीर्घे प्राप्ते खलु। इति दीर्घे अप्राप्ते, नाम दीर्घः न भवति। केन? अकृत्सार्वधातुकयोर्दीर्घः। सम्यक्। इकारोच्चारणं, नाम इकारोच्चारणं क्रियते इति। क्व? अस्मिन् आदेशे, रीङ्आदेशे इत्यर्थः। एवमेव किल, न ईङादेशस्य अयं तत्र अर्थः इत्यर्थः। एतदर्थम् अत्र रीङ् इत्यस्मिन् ईकारः उच्चारितः इत्यर्थः। इकारोच्चारणं नाम तत्र इकारोच्चारणम् अत्र इ इति दृश्यमानं वर्तते, यद्यपि तत्र दीर्घ इत्येव चिन्त्यताम्। एवं खलु। यतः नाम इकारोच्चारणम् अकृत्वा र इत्येव यदि उच्येत इति चिन्तयन्तु। रङ्ऋतः इति यदि उच्येत तर्हि पित्र्यम् इत्यादि तु सिद्ध्येत, परन्तु पित्रीयति इत्यादीनि रूपाणि न सिद्ध्येयुः इति भावः। तर्हि तदेव तत्र नियमः अस्ति। किम्? अङ्गकार्ये कृते पुनर्नाङ्गकार्यं। तर्हि पितृ इति शब्दस्य इत्यत्र यः ऋवर्णः अस्ति तस्य स्थाने रङ् इति कृतः, रङ् इति यदि कथयामः तर्हि एकवारं तत्र अङ्गकार्ये कर्तव्ये, पुनः अङ्गकार्यं, द्वितीयम् अङ्गकार्यं किं वर्तते? अकृत्सार्वधातुकयोर्दीर्घः इति इत्यनेन दीर्घः न स्यात्। दीर्घः यदि न स्यात् तर्हि पित्रीयति इति रूपं नैव सेत्स्यति, पित्रयति अथवा पित्राति, पित्रयति इति किमपि अनिष्टः प्रयोगः भवति। अपेक्षितं तु पित्रीयति। अतः एव अत्र रीङ् इति यः आदेशः सः रङ् इति अनुक्त्वा रीङ् इति, नाम अत्र इकारस्य उच्चारणं कृतं, नाम दीर्घस्य ईकारस्य उच्चारणं कृतम् इत्यर्थः। सम्यक्।
इति एतदर्थं विचिन्त्य तत्र रीङ् इति आदेशः उक्तः। एवं खलु इति अस्ति अस्मिन् विचारे कश्चन विशेषः। सम्यक्, भवतु नाम। यद्यपि मूले अयं विचारः नोक्तः, परन्तु एका जिज्ञासा उत्पद्यते स्म, नाम किमर्थं रङ्घृतः इत्येव खलु वक्तुं शक्यते स्म। पित्र्यम् इत्येव रूपं साधनीयम्, अथवा तदेव रङ्घृतः अकारः उच्चारणार्थः तस्य र इत्येव आदेशः भवति स्म, पित्र्यम् इति रूपं सिद्ध्यति स्म। इति चेत् पित्रीयति इत्यादिषु ईकारः अपेक्षितः, अतः रीङ् इत्यत्र ईकारः उच्चारितः इति भावः इत्यर्थः। सम्यक्, एतावता इदं सिद्धम्। इदानीं सूत्रे, नाम यत् सास्यदेवता इत्यस्मिन् अर्थे यत् नाम सास्यदेवता इत्यस्मिन् अर्थे यत् प्रत्ययः येन सूत्रेण क्रियते, तस्मिन् सूत्रे अन्त्यं किम् अस्ति? इदानीम् अन्त्यः शब्दः कः इति चेत् उषस् इति वर्तते। अतः तत्र उच्यते किं पश्यन्तु, उषो देवता अस्य इति विग्रहः। सम्यक्, नाम अस्मिन् अर्थे तत्र यत् इति प्रत्ययो भवति इत्यर्थः। केन? वायुर्विदृशो यत् इति उषसा यत् इति खलु छेदः सूत्रे, अतः एतेनापि यत् प्रत्ययः भवति। अतः का स्थितिः? उषस् यत्, यतः य अवशिष्यते, उषस्य इति जायते। तत्र कथयति व्याख्याता, भत्वेन पदत्वाभावात् सकारस्य नरुत्वादि इति। नाम यत् प्रत्यये परतः भसंज्ञा खलु भवति। कस्य? अस्य उषस् इति शब्दस्य। अतः पदत्वं न तिष्ठति, पदसंज्ञा न तिष्ठति। अत एव किं न भवति? सकारस्य नरुत्वादि, नाम पदत्वाश्रयणं कृत्वा ससुजुषोरुः इत्यादयः न प्रवर्तन्ते, पदत्वमेव नास्ति। अतः अस्य तु अत्र विद्यमानस्य पदत्वस्य अथवा प्राप्यमाणस्य पदत्वस्य तु भसंज्ञया अथवा भत्वेन एव बाधः कृतः वर्तते, भसंज्ञा च यचिभम् इत्यनेन। अतः उषस्यम् इति रूपं सिद्धं भवति। उषः देवता अस्य इति उषस्यम् इत्युच्यते। सम्यक्, एवञ्च तत्र एतावान् विशेषः अनयोः सूत्रयोः अस्माभिः पठितः। कयोः सूत्रयोः? तदेव वायुर्विदृशसो यत् इत्येकं, पुनश्च रीङ्घृतः इति चापरम्। सम्यक्, ततः परं तत्र सूत्रं पठ्यते अग्रिमं, तद्वर्तते एवम्। अहं सकृत् पठामि। द्यावा पृथिवी शुनासीरमरुत्वदग्निशोमवास्तोष्पतिगृहमेधाच्छ च। पुनः सकृत् पठामि। द्यावा पृथिवी शुनासीरमरुत्वदग्निशोमो, पुनः द्यावा पृथिवी शुनासीरमरुत्वदग्निशोमवास्तोष्पतिगृहमेधाच्छ च। अस्तु, इदं सूत्रं तत्र नाम वायुर्विदृशो यत् इति अष्टाध्याय्यां यत्र पठितं ततः अग्रिमं साक्षात् इदं सूत्रं भवति। अर्थात् चतुर्थाध्यायस्य द्वितीयपादे 31 इदं सूत्रं 32 इदं सूत्रं भवति इति वयं तत्र पश्यन्तः स्मः एव। सम्यक्, तत्र उच्यते शेषपूरणेन मूले सूत्रार्थः उच्यमानः अस्ति। तत्र एषः कथयन्नस्ति, व्याख्याता सूत्रार्थं कथयन्नस्ति, परन्तु ततः अपि पूर्वं वयम् आदौ अस्य सूत्रस्य पदच्छेदं कुर्मः, सः आवश्यकः। तत्र उच्यते
विग्रहः खलु द्रष्टव्यः। द्या वा पृथिव्यौ च न आदौ सर्वादौ पदानि कति सन्ति सूत्रे इति चेत् द्वे एव पदे स्तः। द्या वा पृथ्वीषुणासीर्मरुत्वदग्निः सोमवास्तोष्पतिः गृहमेधात् इति एकं पदं वर्तते पञ्चमी विभक्तेः एकवचनान्तं वर्तते च इति अव्ययपदं वर्तते। सम्यक्। अतः तत्र विग्रहः एवं द्या वा पृथिव्यौ च शुनासीरौ च मरुत्वच्च अग्निशोमौ च वास्तोष्पतिश्च गृहमेधश्च। द्या वा पृथ्वी शुनासीरमरुत्वदग्निशोमवास्तोष्पतिगृहमेधम् तस्मात् द्या वा पृथ्वी शुनासीर्मरुत्वदग्निशोमवास्तोष्पति वास्तोष्पतिगृहमेधात् द्वितीयं पदं च इति उक्तमेव छ द्वितीयं पदं छ इति वर्तते। लुप्तप्रथमान्तनिर्देशः सः वर्तते अथवा लुप्तप्रथमाकं तत्पदं वर्तते नाम ततः प्रथमायाः लुक् कृतः वर्तते सूत्रकारेण। ततः च इति आयाति। च इत्यत्र तु तत्र अव्ययं भवति। सम्यक्। अस्तु। वायुर्ऋतुपितृषु यत् इत्यस्मात् सूत्रात् यत् इति अनुवर्तते सास्य देवता इत्यस्य अनुवृत्तिः वर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। अतः इदानीं व्याख्या नाम सूत्रार्थं प्रति अस्माभिः अस्ति आगन्तव्यम्। किं कथयति व्याख्याता पश्यन्तु। द्या वा पृथिवी शुनासीर मरुत्वत् अग्निशोम वास्तोष्पति गृहमेध एतेभ्यः छो यच्च स्यादित्यर्थः। नाम एतेभ्यः शब्देभ्यः छ प्रत्ययः भवति अपि च यत् प्रत्ययः अपि भवति इत्यर्थः। सम्यक्। अग्रे उच्यते अणः पत्युत्तरपवादस्य चापवादः इति तत्र मूले नाम तत्र आरम्भे प्रकरणस्य आरम्भे अस्माभिः तत्र पठितं खलु औत्सर्गिकः अण केन प्राग्दीप्यतोण अपि च पत्युत्तरपदात् ण्यस्य अपवादः एवं किल। कुतः यतः तत्र पत्युत्तरशब्दोऽपि पठितः खलु एकः कः वास्तोष्पति इति तत्र ण्यप्रत्ययः प्राप्तः भवति केन पत्युत्तरपदान्ताण्यः अर्थात् तदेव तत्र दित्यदित्यादित्यपत्युत्तरपदाण्यः इत्यस्मात् सूत्रात् ण्यप्रत्ययोऽपि प्राप्तः भवति। येषु शब्देषु नाम द्यावापृथिव्यादिषु शब्देषु यत्र यत्र तत्र नाम यः शब्दः पत्युत्तरः नास्ति पत्युत्तरपदः नास्ति तस्मात् तु तत्र अण एव प्राप्तः भवति। तस्य तं प्रबाध्य प्रकृते छ प्रत्ययः प्रवर्तते। पक्षे यत् चाद्यत् इत्यपि खलु उक्तम्। अतः तत्र इति तत्र सूत्रार्थः कर्तव्यः। अपि च अन्ये ये सन्ति नाम एकः एव अस्ति कः यः पत्युत्तरपदः तस्मात् तु तत्र ण्यप्रत्ययं प्रबाध्य प्रकृते छ प्रत्ययः अपि च यत् प्रत्ययः प्रवर्तते इति वक्तव्यम्। अतः रूपद्वयं एतस्य लभ्यते इत्यर्थः। सम्यक्। तदधुना उदाहरणेषु प्रवेष्टव्यं वर्तते। एतावता तु सूत्रार्थविचारः अस्माभिः अत्र कृतः। सम्यक्। किं कथयति उदाहरणे तद् द्रष्टव्यं नाम विकल्पेन उदाहरणद्वयम् अत्र सेत्स्यति। यद्यपि
तत्र सूत्रे कदाचित् एकमेव उदाहरणम् उक्तं स्यात्, परन्तु इतः अग्रे तु विकल्पेन उदाहरणानि स्यात्। नाम अस्य यानि उदाहरणानि सन्ति तत्र विकल्पेन सिद्धिः भविष्यति। नाम एकम् उदाहरणं च प्रत्ययपक्षे भविष्यति, अपरञ्च उदाहरणं यत् इति प्रत्ययपक्षे भविष्यति इत्यर्थः। द्यावा पृथिवीयं, द्यावा पृथिव्यम् इति तत्र उदाहरणद्वयं। तत्र विग्रहः कथमिति चेत् द्यावा पृथिवी देवता अस्य इति विग्रहः उच्यते। तर्हि छ प्रत्ययः केन? द्यावा पृथिवी शुनासीर इत्यादिना सूत्रेण। एवं किल? तस्य इ आदेशः द्यावा पृथिवी ईय। अग्रे कथयति उभयत्र यस्येति इति लोपः। नाम उभयत्र नाम छ प्रत्ययपक्षे किञ्च तत्र यत् प्रत्ययपक्षे चाद्यत् यदपि भवति इत्यपि खलु उक्तम्। अतः यत् प्रत्यये पक्षे च, अतः उभयत्रापि भसंज्ञा लभ्यते। अतः यस्येति चैतन्येन लोपः भवति। अतः द्यावा पृथिवी ईय इत्यवस्थायां वा द्यावा पृथिवी य इत्यवस्थायां वा, तर्हि ईकारस्य लोपे सति एकत्र द्यावा पृथिवु ईय, द्यावा पृथिवीय सु तस्य अं पूर्वरूपं द्यावा पृथिवीयम् इति एकं रूपं सिद्धं भवति। यत् प्रत्ययपक्षे तु द्यावा पृथिवु य, द्यावा पृथिव्य सु अं पूर्वरूपं द्यावा पृथिव्यम् इति रूपद्वयं सिद्ध्यति इति। अग्रिमः शब्दः तत्र पठितः सूत्रे शुनासीर इति। तत्र शुनासीर इति तत्र शब्दस्य आदौ अर्थं कथयति व्याख्याता। पश्यन्तु। शुनो वायुः, अकारान्तः अयं शब्दः। कः? शुन इति। यद्यपि श्वन् इत्यस्य षष्ठीविभक्तेः एकवचने शुनः इति प्रयोगः भवति, तत्र शब्दः भिन्नः, अर्थश्च भिन्नः। कस्य? श्वन् इत्यस्य। प्रकृते तु शुनः इति अकारान्तः शब्दः, तस्य च अर्थः वायुः इति भवति। अग्रे उच्यते सीरः आदित्यः। सीर् इति आदित्यस्य नाम भवति। शुनश्च सीर च शुनासीरौ इति। देवताद्वन्द्वे च इत्यानं। देवताद्वन्द्वे च इति अस्माभिः आनङ्विधिः पूर्वं पठितः वर्तते। अतः तेन अत्र आनङादेशो भवति। सम्यक्। विग्रहः शुनासीरौ अस्य इति शुनासीरः इति किल वर्तते। तत्र मध्ये शुनासीरौ अस्य स्त इति अस्ति। स्त अर्थात् स्तः इति द्विवचनस्य तत्र प्रयोगः भवति। शुनासीरौ अस्य स्तः इति शुनासीरः। तत्र किञ्चित् उपरि अनुस्वारः एव अस्ति। मम हस्ते यः पुस्तकम् अस्ति तद् नावधातव्यं, तत् मार्जनीयम्। अस्तु। तर्हि तदेव सास्यदेवता इत्यस्मिन् अर्थे शुनासीर इति शब्दात् छ प्रत्ययपक्षे किं रूपं? शुनासीरीयं। नाम छ प्रत्ययः इयादेशः आलोपः शुनासीरीय सुप्रत्ययः अं पूर्वरूपादिकं कृत्वा शुनासीरीयम् इति सिद्ध्यति। समीचीनं। यत् प्रत्ययपक्षे तु शुनासीर य अलोपः शुनासीर् य शुनासीर्य सु अं पूर्वरूपं शुनासीर्यम् इति रूपं भवति इत्यर्थः। सम्यक्। इति द्वितीयमिदं रूपं। तृतीयस्य रूपस्य विषये अग्रे चर्चा करिष्यते। अस्तु अस्तु। नाम शुनासीर मरुत्वदग्नि मरुत्वद् इति अपि अग्रे
चर्चयिष्यते। अग्रे किं कथयति व्याख्याता इति पश्यामः। कथयति वायवादित्यवान् इन्द्रः विवक्षितः केन? नैव, अस्तु, समग्रं वाक्यं पश्यन्तु। वायवादित्यवान् इन्द्रः विवक्षितः इति वेदभाष्ये भट्टभास्करः इति। नाम केन? एतेन शब्देन। केन शब्देन? शुनासीर इत्यनेन शब्देन। वायवादित्यवान् इन्द्रः इति वेदभाष्ये भट्टभास्करः कथयति। नाम भाष्यकारः कश्चन वर्तते भट्टभास्करः, तेन इत्थम् अत्र अर्थः स्वीक्रियते। भवतु सम्यक्। अग्रे उच्यते शुनासीरो देवता अस्य इति विग्रहः। अस्तु, तत्तु अस्माभिः रूपसिद्धिः तु कृता एव, परन्तु उपरि यः विग्रहः दृष्टः खलु, शुनासीरौ अस्य स्तः इति शुनासीरः इति यः अर्थः उपरि कृतः खलु, तत्प्रायः तद् वेदभाष्यकारानुसारम् अस्ति वा इति भट्टभास्करानुसारेण। यतः शुनासीरौ अस्य स्तः इति कर्तव्यं यदि, तर्हि तु शुनासीरशब्दात् अच् प्रत्ययः अर्षादिगणत्वाद् वक्तव्यः, मतुपर्थः यदि तत्र वक्तव्यः, ततः विग्रहः कर्तव्यः। किं? शुनासीरः देवता अस्य इति विग्रहः ज्ञातं खलु। नाम वेदभाष्ये भट्टभास्करेण शुनासीरशब्दात् इन्द्रः अर्थः स्वीकृतः अस्ति इत्यर्थः। कुतः? तत्र एवं विग्रहः साधितः आदौ। नाम शुनासीरौ अस्य स्तः, तत्र मतुपर्थे अच् प्रत्ययः इत्येव भाति। यद्यपि सः विषयः व्याख्यात्रा नोक्तः अत्र, परन्तु तथैव भाति दृष्टो। अत एव शुनासीरः देवता अस्य इति पश्चात् विग्रहः कृतः। ततः तत्र शुनासीरीयं शुनासीर्यम् इति रूपद्वयं साधितम् इति एतत् शब्दविषये कश्चन विशेषः। इदानीम् अग्रे तत्र उदाहरणम् अस्माभिः साधनीयं वर्तते। तत्र अग्रे शब्दः वर्तते सूत्रे मरुत्वत् इति। तत्र कथयति मरुत्वान् देवता अस्य मरुत्वतीयं मरुत्वत्यम् इति रूपद्वयं। तर्हि मरुतवान् कश्चन वर्तते, सः देवता, कस्य? अस्य हविषः इति अर्थः। तर्हि मरुत्वत् इति शब्दात् छप् प्रत्ययः, इ आदेशः। मरुत्वत् ईय भसंज्ञत्वात् पदकार्यं न भवति। अर्थात् मरुत्वत् इति तकारस्य पदान्ताश्रितं जष्टुं न भवति, अन्यथा मरुत्वदीयम् इति भवति स्म। परन्तु पदसंज्ञा एव नास्ति इति कृत्वा पदान्तकार्यमपि अत्र न भवति। अतः मरुत्वत् छ इ आदेशः, मरुत्वतीय सु अं पूर्वरूपं मरुत्वतीयं हविः इदम्। पक्षे यत् भवति तत्र तु मरुत्वत्यम् इति प्रयोगो भवति। एवं खलु। मरुत् नाम वायुः। मरुत्वान् वायुः अस्य अस्ति, मरुत् अस्य अस्ति इति मरुत्वान् इति। वायुः देवता कस्य सविधे भवति? सः देवता यस्य। इन्द्रस्य सविधे भवितुमर्हति खलु। अतः तादृशम् अर्थम् अन्यथा प्रयोगः द्रष्टव्यः। नाम क्व व्यवहृतं वैदिके वाङ्मये तद्वा अत्र द्रष्टव्यं। सद्यः तु अस्माभिः व्युत्पत्तिगतः अर्थः यथा यथा लभ्यमानः वर्तते तथा तथा ग्राह्यः। अतः मरुत्वच्छब्दादपि तत्र छप् प्रत्ययः यत् प्रत्ययश्च मरुत्वतीयं मरुत्वत्यम् इति रूपद्वयम् अस्माभिः साध्यते। हविषः विशेषणं भवति। सम्यक्। तत्र अग्रिमः शब्दः दृश्यते।
सूत्रे अग्निशोम इति तत्र विगृह्यते। कथं विगृह्यते तत् पश्यन्तु व्याख्यातारम्। अग्निशोमौ देवता अस्य इति अग्निशोमीयम् इति। नाम अग्निशोमौ इति द्विवचने अस्ति, देवता इति एकवचने अस्ति। कथमेवम् इति भवतां जिज्ञासा कदाचित् स्यात्। नाम उभयोः मिलितयोः अत्र देवतात्वं वर्तते अस्य हविषः, अतः एकवचनत्वं प्रयुज्यते इति अभिप्रायः। तर्हि अग्निशोमौ देवता अस्य इति अग्निशोमीयम् इत्युच्यते। तर्हि अग्निशोम इति शब्दात् अग्निशोम इत्यत्र षत्वं भवति। स च षत्वविधिः अस्माभिः पूर्वं पठिता एव अस्ति। सम्यक्। तत्र अग्नेस्तुतुस्तोमसोमाः इति पूर्वं पठितमासीत्। उदाहरणं किं निर्मातव्यमस्ति? अग्निशोमीयं, तत्र ईकारः यः अस्ति खलु तस्य दीर्घः अपि भवति खलु, अस्माभिः पठितः अस्ति। तत्सूत्रमपि पूर्वं पठितमस्ति। किम्? ईदग्नेः सोमवरुणयोः। तत्र अग्निशोम इत्यत्र अग्निसोम इत्यत्र अग्निशब्दस्य ईकारः भवति दीर्घः। तत्रापि द्वन्द्वः भवति खलु आदौ। कः? अग्निश्च सोमश्च, अग्निसोम इति लभ्यते। ततः ईदग्नेः सोमवरुणयोः इत्यनेन अग्नि इत्यस्य ईकारस्य ईदादेशः भवति अग्नि। अपि च तत्र अग्नेः स्तुतुस्तोमसोमाः इति षत्वप्रकरणस्थेन सूत्रेण षत्वं विधीयते। अग्निशोम, ततः विग्रहः अयं। कः? अग्निशोमौ देवता अस्य इति अग्निशोमीयम्। एवं किल? पक्षे अग्निशोम य, नाम यत् प्रत्ययपक्षे यति परतः तत्र अग्निशोम इत्यत्र मकारोत्तरवर्ती यः अकारः तस्य लोपः भवति बस् यस्य इति चैतन्येन। अतः अग्निशोम य अग्निशोम्य, सु अम् अग्निशोम्यम्, इदं हविः अग्निशोम्यम् अथवा अग्निशोमीयम् इति वा। अग्रिमः शब्दः वर्तते सूत्रे वास्तोष्पति इति। तत्र कथयति वास्तुनः पतिः वास्तोष्पतिः रुद्रः इति। एवं किल? तत्र कथयति, अस्तु, नाम वास्तोष्पतिः इति रुद्रस्य नामान्तरं। रुद्रः कः? रोद इति दुष्टान् राक्षसान् अधर्मिणः वः यः सः रुद्रः। तस्यापि विशिष्टा व्युत्पत्तिः अस्ति, अग्रे पठिष्यते। भवतु नाम कथयति निपातनात् अलुक्षत्वञ्च। एवं किल? वास्तुनः पतिः इति खलु उच्यते। तर्हि तत्र वास्तोष्पति इति रूपं कथं? नाम एकमेव पदं तत्। कथम् इति चेत् तत्र षष्ठी या वर्तते तस्याः निपातनात् अलुक् भवति। अपि च षत्वमपि निपातनादेव भवति। व्यस्ते पदे तु तत्र वास्तुनः पति इति श्रूयते, अतः वास्तु इति शब्दः नपुंसकलिङ्गे। समस्ते पदे तु वास्तोष्पति इति वास्तोः इतिवत् श्रूयते। नाम नपुंसकाश्रितं कार्यं तत्र न भवति समस्ते पदे। एवं खलु? यथा वस्तु वस्तुनः, वास्तु वास्तुनः, परन्तु गुरु गुरोः इति। तर्हि समासे तु अत्र वास्तोः इति वर्तते, तत्र च षष्ठ्याः अलुक्। एवं किल? अपि च षत्वमपि निपातनादेव, नाम अस्मिन् सूत्रे निपातनवशादेव भवति इत्यर्थः।
वास्तोष्पति इति शब्दः अत्र निपातितः, अतः एषा निपातनेन व्यवस्था ज्ञातव्या, पृथक्तया सूत्रं नास्ति। प्रकृते विभक्तेः अलुगर्थम् अपि च तत्र षत्वार्थं वा निपातनादेव तद् ज्ञातव्यम्। अग्रे उच्यते रुद्रः खलु वै वास्तोष्पतिः इति ब्राह्मणग्रन्थेषु एवं रीत्या वास्तोष्पतिशब्दस्य निर्वचनं कृतं वर्तते। अमरस्तु इन्द्रपर्यायेषु वास्तोष्पतिः सुरपतिः इत्याह, नाम इन्द्रस्यापि नामान्तरं वास्तोष्पतिः इति भवति इति तत्र उक्तवान्। अग्रे वास्तोष्पतिर्देवता अस्य वास्तोष्पतीयं वास्तोष्पथ्यम् इति रूपद्वयं, नाम एतेन सूत्रेण सास्यदेवता इत्यस्मिन् अर्थे छप्रत्ययः, छप्रत्ययपक्षे वास्तोष्पतीयम् इति रूपं, यत्प्रत्ययपक्षे वास्तोष्पथ्यम् इति रूपं भवति। सम्यक्। अन्तिमशब्दः सूत्रे तत्र दृश्यते गृहमेध। अपि च अत्र अवधानं कर्तव्यं, मूले तु रूपद्वयमेव उक्तं ग्रन्थकारेण, द्यावा पृथिवीयं द्यावा पृथिव्यं, शुनासीरीयं शुनासीर्यम्। अत्र च वास्तोष्पतीयं वास्तोष्पथ्यम् इति रूपद्वयं, नाम अन्यानि यानि रूपाणि सन्ति तानि रूपाणि तु व्याख्यात्रा उक्तानि सन्ति, मूलकारः त्यक्तवान् अस्ति, नाम विशेषः नास्ति। सूत्रं दृष्ट्वा भवन्तः स्वयमपि तेषां रूपाणां निर्माणं कर्तुं शक्यन्त्येव इति धिया। अग्रे अन्तिमशब्दः वर्तते गृहमेध। कथयति गृहमेधो देवता अस्य गृहमेधीयं गृहमेध्यम् इति। तत्र कश्चन देवः, तस्य नाम गृहमेधः इति। कस्य देवस्य नाम इति एतदर्थं तु तत्र वैदिकवाङ्मयं द्रष्टव्यं भवति। तत्र अमरकोशकारः गृहमेधिन् इति शब्दं व्याख्याति। गृहैर्दारैर्मेधते सङ्गच्छते इति गृहमेधृसङ्गमे सुप्यजातॄणिनिस्ताच्छील्ये अस्तु गृहस्थः इति लौकिकः अर्थः द्रष्टव्यः, दत्तः वर्तते शब्दकल्पद्रुमे। वेदे तु कस्मै देवाय एषा संज्ञा उक्ता अथवा पृथगेव कश्चन देवो ग्राह्यः गृहीतो वा इति वेदे अन्वेष्टव्यं भवतु। नाम तत्र गृहमेधो देवता अस्य इति गृहमेधशब्दात् छप्रत्ययपक्षे ईयादेशे गृहमेधीयम् इति रूपं सिद्ध्यति। यत्प्रत्ययपक्षे तु गृहमेध्यम् इति रूपं भवति इति। एवं किल इति अयं विशेषः तत्र द्यावा पृथ्वीशुनासीर्मरुत्तदग्नि सोमवास्तोष्पति गृहमेधाच्छ इत्यस्मिन् सूत्रे। समीचीनम्। इदानीं तत्र अस्माभिः अग्रिमं सूत्रं प्रविश्यते। अग्रिमं सूत्रं भवति अग्नेर्ढक् इति। एवं खलु अग्नेः का विभक्तिः? पञ्चमी विभक्तिः। किं वचनम्? एकवचनं। ढकु ढकु इति प्रथमान्तं। सम्यक्। सूत्रार्थः न मूले दत्तः न च अत्र दत्तः, अतः अस्माभिः स्वयमेव सूत्रार्थः कर्तव्यः। सास्यदेवता इति तु अनुवर्तते एव, परन्तु अग्निशब्दविषये तत्र वार्तिकम् एकं पठितं। किं सर्वत्राग्निकलिभ्यां ढग्वक्तव्यः, नाम तदेव व्याख्याता कथयति तत्र आग्नेयमिति उक्त्वा किं कथयति व्याख्याता, तत्र अवधानं कुर्वन्तु। प्राग्दीव्यतीयेषु
अर्थेषु एव अयं प्राग्दिव्यतीयेषु अर्थेष्वयं नाम सास्य देवता केवलः इति यः अर्थः उक्तः तस्मिन्नेव अर्थेन सर्वत्राग्निकलिभ्यां ढग्वक्तव्यः इति सूत्रद्वारा तत्र प्राग्दीव्यतः इत्यतः पूर्वं ये केऽपि अर्थाः उक्ताः सर्वेषु अपि अर्थेषु अग्निशब्दात् ढक् प्रत्ययः मन्तव्यः तत्र च सास्य देवता इत्यपि अर्थः वर्तते इत्यर्थः। अतः अग्निः देवता यस्य हविषः सः देवः तत् हविः आग्नेयं हविः एवं खलु। अतः इदं रूपम् अत्र भवति सिद्धम्। सम्यक्। ततः अग्रिमं सूत्रम् अग्नेर्ढक् अत्र तावानेव विशेषः। अग्निशब्दात् ढक् ढस्य स्थाने एयादेशः अग्नि एय भत्वात् इलोपः आदिवृद्धिश्च आग्न एय आग्नेय एवं खलु। अतः आग्नेयम् इति सिद्ध्यति। अस्तु अग्रिमं सूत्रं प्रविशामः। सूत्रं भवति एवं कालेभ्यो भवत् तत्र कालेभ्यः इति पञ्चमी विभक्तेः एकवचनं भवति एवं खलु। मूलशब्दः कः कालः इति भवत् भवत् इति अव्ययपदं भवति। एवम् अत्र सास्य देवता इत्यनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येतत् सर्वमपि लभ्यते। एवं खलु। तर्हि तत्र सूत्रार्थः कर्तव्यः। व्याख्यातारं पश्यन्तु। कालवाचिभ्यः भवे अर्थे येन विशेषणेन ये प्रत्ययाः वक्ष्यन्ते ते सास्य देवता इत्यर्थे कालवाचिभ्यः तेनैव विशेषणेन भवन्ति इत्यर्थः। अत्र कश्चन विशेषः अस्ति, अवधानं कर्तव्यम्। तत्र भवन्तः यदि शैशिकप्रकरणे तत्र तत्र भवः इति सूत्रं यदि पश्यन्ति तत्र अष्टाध्यायीं यदि भवन्तः उद्घाट्य पश्यन्ति तर्हि अत्रैव द्वितीयपादे एव 91तमं सूत्रं भवति। किं तत्र भवः नैव नाम तत्र शेषे इति सूत्रं वर्तते। अत्र अस्मिन्नेव चतुर्थाध्यायस्य द्वितीयपादस्य 91तमं सूत्रं वर्तते। ततः आरभ्य तत्र येषु अर्थेषु प्रत्ययाः उच्यन्ते ते शैशिकप्रत्ययाः इत्युच्यन्ते। अतः एव शैशिकप्रकरणं तद्। तत्र च तत्र भवः इत्यस्मिन् अर्थे अपि प्रत्ययः भवन्ति। सम्यक्। अतः तत्र भवः इत्यादिषु अर्थेषु ठयादयः प्रत्ययाः तत्र भवन्ति। सम्यक्। तर्हि अत्र किम् उच्यते तत्र अवधानम् अस्माभिः कर्तव्यं वर्तते। तन्नाम तत्र शैशिके येभ्यः शब्देभ्यः तत्रापि कीदृशेभ्यः शब्देभ्यः कालवाचिभ्यः शब्देभ्यः नाम कालवाचिभ्यः शब्देभ्यः भवे अर्थे नाम स च अर्थः शैशिकः अर्थः वर्तते।
भवे अर्थे येन विशेषणेन ये प्रत्ययाः वक्ष्यन्ते। यद्विशेषणमादाय ये प्रत्ययाः तत्र वक्ष्यन्ते। वयं सर्वत्रापि पूर्वं कस्माच्चित् प्रातिपदिकात् प्रत्ययस्य विधानं कथयामः। स च प्रत्ययः कस्मिंश्चित् विशिष्टे अर्थे भवति। किञ्च तत्र किञ्चन विशेषणम् अपि विवक्षितं भवति। अर्थात् प्रकृतिप्रत्ययोः तत्र मेलनेन किमपि विशेषणपदं तत्र सिद्धं भवति। विशेष्यं तु किमपि अन्यत् भवति। यथा दाशरथिः कः रामः, दाशरथिः विशेषणं भवति इति। ते सास्यदेवता इत्यर्थे कालवाचिभ्यः तेनैव विशेषणेन भवन्ति इत्यर्थः। नाम तत्र कालवाचिभ्यः ये प्रत्ययाः भवार्थे शैशिके प्रकरणे वक्ष्यन्ते। सम्यक्। ते सास्यदेवता इत्यस्मिन् अर्थे अत्र अतिदिश्यन्ते। अर्थात् सास्यदेवता इत्यस्मिन् अर्थे नाम ते प्रत्ययाः अपि भवन्ति इति। अतएव कालेभ्यः भाववत् इत्युक्तम्। नाम कालवाचकेभ्यः शब्देभ्यः ठञ् एण्यण् इत्यादयः प्रत्ययाः तत्र भवार्थे नाम शैशिके प्रकरणे भवार्थे वक्ष्यन्ते। सम्यक्। प्रत्ययः तत्रत्यः सरलतया विषयः एषः यदि अवगन्तव्यः। प्रत्ययः तत्रत्यः, प्रातिपदिकमपि तत्रत्यं, परन्तु प्रकृते अपि च कीदृशं प्रातिपदिकं तद् कालवाचकं प्रातिपदिकं। प्रकृते सास्यदेवता इत्यस्मिन् अर्थे ते यथावत् विधीयन्ते इत्यर्थः। नाम रूपाणि तथैव भविष्यन्ति, अतः तत्र भवन्ति अत्र च भवन्ति। रूपेषु भेदः नास्ति, अर्थे भेदः भविष्यति। प्रकृते कालार्थः भविष्यति, तत्र तु सः अर्थः यः तत्र भवः इत्यादिः यः अर्थः उक्तः सः अर्थः तत्र भविष्यति इति भेदः। सम्यक्। तत्र एतावद् उक्त्वा ततः उदाहरति किं पश्यन्तु। मासिकं प्रथमम् उदाहरणमस्ति। तत्र कथं विग्रहः? मासो देवता अस्य इति विग्रहः। तर्हि पश्यन्तु, कालाठञ् नाम कालाठञ् इत्यनेन ठञ् प्रत्ययः भवति। कः? भवार्थे तत्र शैशिके। मासे भवः मासिकः, परन्तु प्रकृते कालवाचकः शब्दः प्रत्ययः तत्रत्यः भवार्थकः, अर्थः अत्रत्यः सास्यदेवता इति। अतः मासः देवता अस्य इति विग्रहः तत्र क्रियते। अतः मासिकम् इति रूपं निर्मीयते। नाम अस्य हविषः अथवा यस्य कस्यापि तत्र विशेषणं हविः। नाम मासिकम् इति विशेषणं विशेष्यं हविः खलु वर्तते। अतः एवं व्यवस्था एतेन सूत्रेण ज्ञातव्या। कालाठञ् पश्यन्तु, कालाठञ् इति अत्र नोक्तं। कालाठञ् तु तत्र शैशिके वक्ष्यते, परन्तु सः प्रत्ययः अत्र स्वीक्रियते सास्यदेवता इत्यस्मिन् अर्थे। कालवाचकः शब्दस्तु समानः एव। तत्र कालवाचकः शब्दः यः ग्राह्यः स एव अत्रापि गृहीष्यते। कुतः? यतः तत्र कालाठञ् इत्युक्तम्, अत्र कालेभ्यो भवत् इत्युक्तम्। तत्र कालात् एकवचनमस्ति, अत्र कालेभ्यः बहुवचनम् अस्ति। तत्र बहुत्वेन एकत्वेन च तथा व्यत्यासः नास्ति। एकवचनेन तत्र सर्वेषामपि कालवाचिकानां ग्रहणं भवितुम् अर्हति, बहुत्वेन तु भवत्येव इति। ततः अपरं रूपं पश्यन्तु, प्रावृषेण्यम् इति। कथं तत्र पश्यन्तु, विग्रहं पश्यन्तु। प्रावृट् देवता अस्य इति विग्रहः उच्यते। प्रावृट् अर्थात् तद् वर्षणं, वृष्टिः। तर्हि तत्र प्रावृष इति षकारान्तात् शब्दात् पश्यन्तु, सूत्रम् अग्रे पठिष्यते। तत्र भवादिषु अर्थेषु शैशिकप्रकरणे प्रावृष एण्यः, तेन एण्य इति प्रत्ययः। मया पूर्वम् एण्यण इति उक्तं खलु, न तन्न एण्य इति प्रत्ययः। भिन्नः कश्चन प्रत्ययः वर्तते
टेण्यण् तन्न अत्र तु एण्य इति अकारान्तः प्रत्ययः। अतः प्रावृषशब्दात् एण्य इति भवति। प्रावृष एण्य प्रावृषेण्य। तत्र भवाद्दिषु अर्थेषु तत्र भविष्यति शैशिके, परन्तु प्रकृते तु सास्यदेवता इत्यस्मिन् अर्थे तत्रत्यः प्रत्ययः प्रकृते भविष्यति इति भेदः। अतः एव तत्र उक्तं भववत् इति। नाम कालेभ्यो भवत् प्रत्ययाः अग्रे ये उक्ताः ते प्रकृते सास्यदेवता इत्यस्मिन् अर्थे अपि भवेयुः इत्युच्यते। एवमेव तत्र आर्धमासिकं सांवत्सरिकं वासन्तम् इत्यादयः प्रयोगाः वृत्तौ ये उदाहृताः तेऽपि अत्र उदाहरणत्वेन स्वीकर्तुं शक्यन्ते इति। एतावान् विशेषः कालेभ्यो भवत् इति सूत्रगतः भवति। अद्य तावत् वयम् अद्यतनं पाठम् अत्रैव उपसंहरामः। इतः अग्रे वयम् अग्रिमे पाठे अग्रिमं सूत्रमादाय उपस्थिताः भविष्यामः। अतः अत्रैव अद्यतनपाठः उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितप्रकरणस्यास्य 11 पाठः, तद्धितेष्वपि रक्ताद्यर्थकप्रकरणस्यास्य 11 पाठः एषः सम्पन्नतामगात्।